श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तन् तेषां च योगमित्तमा श्रीभगवानुवाच मय्या वेशमनो ये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्तमतमा मताः ये च ये त्यक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचित्यं च कूटस्थमलचलन् ध्रुवन् संयमेन्द्रियैग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मा सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिदुर्खन् देहवद्विवाप्यवाणी कर्मा मयि संत्परा अन योग ध्यान उपासते तेषाहत्सुर्थ मृत्यु संसार सागरा भवामी न चिरा मय्याचेत मय्येव मनाधत्स्व मयि निवेशय निवसिषसि मय्येव अथ न संशय